अस्तु यथाक्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो नमस्काराः, स्वागतम् अस्मिन् वर्गे। अद्य वयं किञ्चित् सतिसप्तम्याः विषयं पुनरवलोक्य अग्रे पुनः सन्धिविषये किञ्चित् पठामः। वयं प्रथमं वयं गतकक्षायाः पाठं किञ्चित् पुनरावर्तनं कुर्मः। अहं दृश्यं संविभाजयामि। अस्तु, अस्माकं गतकक्षायाः पाठं किञ्चित् गतकक्षायां वयम् एकम् अंशं पठितवन्तः, यः परीक्षा निमित्तं आवश्यकः नास्ति। तथापि किञ्चित् वयं पठामः। तत्र सतिसप्तमी प्रयोगं वयं गतासु कासुचन कक्षासु पठितवन्तः। वयं जानीमः क्रियाद्वयम् अस्ति। क्रियाद्वयम् अस्ति। क्रियाद्वयस्य प्रवर्तनं स्थूलतया समाने एव समये भवति। दे ब्राड्ली हैपन् अराउंड द सेम टाइम। इदानीं गतवर्षे किमपि अभवत्। गतवर्षे अहं किं भारतदेशं गतवान्। इदानीं छात्रः पुस्तकं पठति, तर्हि मयि गते छात्रः पठति, एवं तथा प्रयोगः न दृश्यते। तत्र क्रियाद्वयस्य अन्तर्भावे समयः बहु दीर्घः अस्ति। अतः सतिसप्तम्याः प्रयोगः सामान्यतया एतस्मिन् सन्दर्भे नास्ति। सामीप्यं भवेत्, क्रियाद्वयस्य सामीप्यं भवेत्, किञ्चित् सामीप्यं भवेत्, तर्हि सतिसप्तम्याः प्रयोगः उचितः। इदानीं यथा वयं दृष्टवन्तः, रामे वनं गते दशरथः दिवङ्गतः इति। अस्तु, अत्र वयं दृष्टवन्तः सतिसप्तम्याः प्रयोगः बहुभिः प्रत्ययैः कर्तुं शक्नुमः। अत्र शत्रु वा शानच् वा वर्तमानकालनिमित्तं शत्रु शानच् अथवा कर्मणि शानच्, भूतकालनिमित्तं क्तवतु क्त प्रत्ययौ स्तः। अत्र पठितवान् बालकः पठितवती बालके तथा वयं वदामः। पठन् बालकः पठति बालके इति सतिसप्तम्याः प्रयोगः। अत्र सूक्ष्म अर्थभेदाः सन्ति। अस्माकं परीक्षानिमित्तं एतस्य अपेक्षा नास्ति, परन्तु सूक्ष्म अर्थभेदाः सन्ति। when we use shatra versus when we use tavatu or kta, there is a small subtle difference in meaning. अर्थभेदः कः इत्युक्ते क्रियाद्वयस्य क्रमं सूचयति. It indicates the order of the two kriyas. वयं प्रथमं
शत्रु इत्यस्य प्रयोगं कुर्मः चेत् तत्र किं भवति अस्तु किञ्चित् बृहतीकरोमि अत्र पश्यन्तु बालकः पुस्तकं पठितवान् अस्ति शिक्षकः आगच्छति एतस्य सतिसप्तमी प्रयोगः अत्र पश्यन्तु पठितवान् इति भूतकालस्य प्रत्ययः उपयुज्यते बालके पुस्तकं पठितवती शिक्षकः आगच्छति इति सतिसप्तम्याः प्रयोगः तर्हि अत्र अर्थभेदः कः नाम इफ् यु यूस् क्तवतु प्रत्यय तर्हि प्रथमं शिक्षकः बालकः पुस्तकं पठति तदनन्तरं शिक्षकः आगच्छति इति अर्थः यदि अस्तु प्रथमं परन्तु यदि वयं वर्तमानकालं किमपि प्रत्ययम् उपयुज्य वदामः चेत् बालके पुस्तकं पठति शिक्षकः आगच्छति तर्हि कार्यद्वयं क्रियाद्वयमपि एकस्मिन्नेव समये प्रचलति बालकः पुस्तकं पठन् अस्ति तस्मिन्नेव समये शिक्षकः आगच्छति बालके पुस्तकं पठति शिक्षकः आगच्छति at the same time the boy is reading the book the teacher arrives iti arthah api cha bhavishyat kala rupani vayam prayunchmahe chet balakah pustakam patishyan asti balake pustakam patishyati shikshakah agacchati tarhi first the teacher arrives tad anantaram balakah pustakam patishyan bhavati iti so he will be reading on the teacher arriving iti arthah pratamam shikshakah agacchati anantaram balakah pustakam patishyan asti iti tatra tatparyam yadi vayam sati saptami prayogam kurmah astu parantu this is a very very subtle point asmakam jnanartham eva vadami parikshartham evam प्रश्नाः न भविष्यन्ति अस्माकं पुस्तके अपि एतस्मिन् विषये चर्चा नास्ति स्थूलतया एकस्मिन् एव समये क्रियाद्वयं प्रचलति चेत् सतिसप्तम्याः प्रयोगः इति चिन्तयन्तु जानन्तु तदेव पर्याप्तम् अस्तु इदानीम् अस्तु इतोपि सतिसप्तम्याः विषये प्रश्नाः सन्ति वा प्रश्नाः सन्ति चेत् इदानीं प्रष्टुम् अर्हन्ति अथवा वयं किञ्चित् अग्रे गच्छामः अस्तु तर्हि वयं किं कुर्मः अहं किञ्चित् नूतनविधम् एकम् अभ्यासं सज्जीकृतवान् अस्मि तद् वयं कुर्मः कस्मिन् विषये नाम सन्धिविषये वयं सन्धिचतुष्टयं पठितवन्तः व्यञ्जनसन्धिचतुष्टयं पठितवन्तः तद् प्रथमं किञ्चित् पुनरावर्तनं कुर्मः अस्तु प्रथमम् एकवारं किं कुर्मः वयं माहेश्वरसूत्राणि वदामः अस्तु कोऽपि एकः अनुवदति वा अहं वदामि कोऽपि एकः अनुवदति वा अस्तु भाग्या महोदय भवती कृपया वदतु अहं अस्तु अत्र किम् उच्यते अस्तु अथ माहेश्वरसूत्राणि अ इ उण ऋ लृक् ए ओङ् ऐ औच् हय वरट् लन्
लन् ञमङणनं ञमङणनं झभञ् झभञ् घढधश् घढधश् जबगडदश् जबगडदश् खफछठथ खफछठथ चटतव चटतव कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि अस्तु पुनः एकवारम् अथ माहेश्वरसूत्राणि अथ माहेश्वरसूत्राणि अ इ उण् अ इ उण् ऋलिक् ऋलिक् ए ओङ् ए ओङ् ऐ औच् ऐ औच् हयवरट् हयवरट् लण् लण् ञमङणनं ञमङणनं झभञ् झभञ् घढधश् घढधश् जबगडदश् जबगडदश् खफछठथ खफछठथ चटतव चटतव कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि अस्तु उत्तमं धन्यवादः अस्माकम् अत्र अस्तु प्रत्याहारः कः इति जानीमः प्रत्याहारः नाम अक्षराणां ग्रहणं सङ्ग्रहः कथं प्रत्याहारः क्रियते इति चेत् प्रथमम् एकम् अक्षरं स्वीकुर्मः अपि च अन्ते एकः यः अक्षरः अस्ति तम् अक्षरं चिनुमः इदानीं अच् नाम अकारात् आरभ्य चकारपर्यन्तम् अत्र ये स्वराः अन्ते अस्तु ये वर्णाः अन्ते सन्ति नाम न क ङ च ते उच्चारणार्थमेव ते न गृह्यन्ते अतः अत्र अ इ उ अच् नाम अ इ उ ऋ ल ए ओ ऐ औ इति सर्वे स्वराः गृह्यन्ते इति अर्थः तथैव हल् हल् नाम हकारात् आरभ्य पुनः हकारपर्यन्तम् इत्युक्ते सकारपर्यन्तम् इति चिन्तयन्तु सर्वे अक्षराः अत्र हय वर ल यम न न झभ घ ढ ढ इति सर्वं सर्वे वर्णाः गृह्यन्ते ते सर्वे व्यञ्जनानि इति अतः अच् नाम ववेल्स् हल् नाम व्यञ्जनानि अपि च वयं मुख्यं इतोपि किं प्रत्याहारचतुष्टयं दृष्टवन्तः ते के इति किञ्चित् पुनरवलोकनं कुर्मः अस्तु अच् प्रथमम् अच् नाम अच् नाम स्वराः तथा हल् हल् नाम व्यञ्जनानि इति अस्तु इदानीं किञ्चित् इतोपि पृच्छामि अहम् एकम् अथवा एकां पृच्छामि सः अथवा सा एव कृपया वदतु इदानीं
अस्तु एवं कुर्मः वयं सन्धिचतुष्टयं दृष्टवन्तः तत्र प्रथमम् एकं पृच्छामि खर् इति एकः प्रत्याहारः अस्ति खर् प्रत्याहारेण के के वर्णाः गृह्यन्ते इति प्रश्नः अहं पुनः अत्र दर्शयामि खर् ख इति अत्र भवन्तः द्रष्टुं शक्नुवन्ति अत्र ख इति अस्ति रेफपर्यन्तं प्रत्याहारः के अत्र वर्णाः अन्तर्भवन्ति इति प्रश्नः अहं प्रश्नं पृच्छामि अद्य कः आरम्भं करोति एकनिमिषम् अस्तु सजीव महोदय भवान् कृपया आरम्भं करोति वा अत्र खर् नाम किम् करोमि महोदय ख ख फ छ ठ थ छ ट त क प श श स इत्यादि इति अस्तु श श स इदानीं त्यजतु अस्तु क्षम्यताम् श श स विहाय खप छटत छटत कप के वर्णाः ते कठोरव्यञ्जनाः उत्तमम् अस्तु खर् whenever we hear khar we can think of them as harsh अथवा hard consonants तेषां संस्कृते कठोर व्यञ्जनानि अथवा कर्कश व्यञ्जनानि अथवा खर व्यञ्जनानि इत्यपि जनाः वदन्ति खर् व्यञ्जनानि इति अस्तु खर् नाम हार्श् अथवा हार्ड् अत्र वर्गप्रथमाः अपि च वर्गद्वितीयाः इति वर्गप्रथमाः द्वितीयाः अत्र पश्यन्तु खप छठ थ इति वर्गद्वितीयाः छठ थ कप वर्गप्रथमाः अतः वर्गप्रथमाः प्लस् वर्गद्वितीयाः form the harsh अथवा hard consonants अपि च अस्तु श श स इति एवं तद् इतोपि केचन वर्णाः सन्ति अस्तु इदानीं हार्श् अथवा हार्ड् इदानीम् अहं पृच्छामि अश् इति एकः प्रत्याहारः अस्ति अश् इति प्रत्याहारः अश् इति प्रत्याहारेण के वर्णाः गृह्यन्ते इति इदानीं प्रश्नः अस्तु कः उत्तरं ददाति एकनिमिषम् अस्तु राम महोदय भवान् वदति वा अश् इति प्रत्याहारः अत्र आरभ्य इष् पर्यन्तं स्वीकरणीयम् अत्र आ इ उ ऋ ल ए ओ ऐ औ हय हाय वर ल ञम ङ न झ भ घ ढ ध ज ब ग ड द अस्ति सन्ति अत्र उत्तमम् उत्तमं तर्हि ते के अस्तु अत्र अश् नाम अच् इति वयं जानीमः स्वराः इति अच् इति स्वराः वयं जानीमः अश् नाम अच् प्लस् अत्र हकारात् आरभ्य शकारपर्यन्तं तर्हि हश्
हश् हाँ अच् स्वराः इति वयं जानीमः अच् स्वराः हश् नाम किम् मृदुव्यञ्जनानि सन्ति अत्र मृदुव्यञ्जनानि साफ्ट् खर् नाम हार्ड् अश् नाम साफ्ट् अत्र vowels are also considered soft they are not hard vowels are considered soft तथा एव हश् नाम मृदु व्यञ्जनम् अत्र संस्कृते तु मृदु इति वयं वदामः मृदुव्यञ्जनानि अस्तु ते के अत्र वयं खर् इति वर्गप्रथमाः वर्गद्वितीयाः इति ज्ञातवन्तः हश् नाम वर्गीयव्यञ्जनानि के के तत्र अन्तर्भवन्ति तृतीयाः तदनन्तरं चतुराः वर्णानि सन्ति अत्र तदनन्तरम् अनुस्वाराणि सर्वाणि अपि अत्र सन्ति उत्तमम् उत्तमम् अपि च हयवरल इत्यपि अस्तु अत्र ञमङणन इति अनुनासिकवर्णाः तत्र किं वर्ग पञ्चमाः इति चिन्तयामः वर्गपञ्चमाः they are the fifth in the varna in the varga अतः वर्ग तृतीयाः प्लस वर्ग चतुर्थाः प्लस वर्ग पञ्चमाः प्लस हयवर इति ल इति अपि च स्वराः अपि स्वराः महोदय ह इति कर्कषव्यञ्जनं नास्ति वा क्षम्यतां तत् महाप्राणः अस्ति क्षम्यतां महाप्राणः सत्यं क्षम्यतां न यत् भवती वदति तत् सत्यमेव महाप्राणः सत्यम् अस्तु अतः अत्र 1+2 इति चिन्तयन्तु तत्र हार्श आर् हार्ड कॉन्सोनेंट्स ख ख छ छ ते सर्वे हार्श आर् हार्ड यदा वयं वदामः चेदपि वयं द्रष्टुं शक्नुमः दे साउंड अ बिट हार्श परन्तु थर्ड फोर्थ एंड फिफ्थ ग घ ङ ज झ ङ ते सर्वे सॉफ्ट मृदु व्यञ्जनानि सन्ति अपि च स्वराः अपि मृदु एव अतः ते वर्ग तृतीयाः चतुर्थाः पञ्चमाः थर्ड फोर्थ एंड फिफ्थ अपि च हयवर ल इति अस्तु मुख्यः अंशः अस्ति खर् नाम हार्श आर् हार्ड दे आर द थर्ड एंड फोर्थ अश् नाम सॉफ्ट दे आर द थर्ड क्षम्यताम् अत्र फर्स्ट एंड सेकंड अत्र थर्ड फोर्थ एंड फिफ्थ इति अस्तु इदानीं प्रथमं वयम् एकं सन्धिं दृष्टवन्तः जस्त्व सन्धिः इति इदानीं जस्त्व सन्धे मुख्यः प्रत्याहारः अस्ति जश् जश् नाम किम् इति वयं पश्यामः इदानीं वेंकटरामन् महोदय भवान् वदति वा जश् नाम किम् किमपि न श्रूयते वर्ग व्यञ्जनं प्लस स्वराः मृदुव्यञ्जनं न जश् एव केवलं जश् जश् वर्णः ज ब ग द द श द द आम् तर्हि जब गडद के वर्णाः सन्ति
के वर्णाः ये वर्णाः जस्व सन्ति आम् सत्यं जष्ट्व सन्धेः आदेशः परन्तु अत्र वर्ग प्रथमाः वा द्वितीयाः वा तृतीयाः वा ये वर्णाः तृतीयाः उत्तमम् उत्तमं वर्गतृतीयाः तृतीयाः इदानीं जष्ट्वसन्धौ जश् इति आदेशः भवति इट् इस् दि सब्स्टिट्यूशन् जश् नाम वर्गतृतीयाः सो इट् इस् अ साफ्ट् सन्धि इति चिन्तयन्तु साफ्ट् सन्धि अत्र पश्यन्ति चेत् मृदुव्यञ्जनानि वर्गतृतीयाः चतुर्थाः पञ्चमाः च अत्र जष्ट्वसन्धौ आदेशः वर्गतृतीयाः दिस् इस् द साफ्ट् सन्धि कदा साफ्ट् सन्धि आगच्छति इति चेत् whenever there is a soft varna then the soft sandhi agachati idanim astu evam किम् उदाहरणम् अस्ति जष्ट्वसन्धेः महद्यशः यद्यपि यद्यपि इति स्वरसन्धिः किल अत्र क्षम्यताम् आम् यद्यपि वाङ्मयम् इति आम् वाङ्मयम् इति अनुनासिकसन्धिः अत्र अनुनासिकसन्धिः वाक् ईशः इति चिन्तयतु उड्डयते उड्डयते किं वाक्यं महोदय उड्डयते उड्डयते उत्तमम् अस्तु अस्तु तद् अग्रे वयं पश्यामः अस्तु अत्र पश्यन्तु परनिमित्तं अस्तु वस्तुतः जष्ट्वसन्धेः निमित्तं नास्ति अकार्डिङ्ग् टु पाणिनि सूत्रम् इट् इस् नाट् देर् परन्तु केचन जनाः this seems a bit easier to remember whenever there is a soft consonant as the paranimittam soft consonant as the paranimittam atra swaraha api soft consonant eva santi tarhi this also becomes soft atra adesha rupena this also becomes soft which soft nama varga tritiyaha eva so this ka becomes ga vag ईशः इति भवति एवं भवति अत्र उत् डयते तत्र डकारः मृदुव्यञ्जनम् अस्ति इट् इस् अ साफ्ट् कान्सनेण्ट् डकार अतः अत्र तकारस्य तृतीयव्यञ्जनम् अस्ति डकारः एव उड् डयते इति भवति उड्डयते इति भवति जष्ट्वसन्धिः so it is a soft sandhi whenever a soft consonant or vowel follows then that varna sthani itself gets a soft or becomes softer for ease of pronunciation pratamam जष्ट्वसन्धिः तदनन्तरं वयं दृष्टवन्तः चर्त्व अस्तु तदनन्तरं स्तुत्व ष्टुत्व तद् वयम् इदानीं अवलोकयामः परन्तु चर्त्वसन्धिः इति प्रथमं वयं कुर्मः so the चर्त्वसन्धि is the harsh analog of जष्ट्वसन्धिः चर् अस्तु चर् प्रत्याहारः आदेशरूपेण आगच्छति ये वर्णाः चर् प्रत्याहारे अन्तर्भवन्ति ते आदेशरूपेण आगच्छन्ति चर्त्वसन्धौ इदानीं चर् नाम किम् इति वयं पश्यामः अत्र किम् अस्ति चर् अत्र अस्तु कः उत्तरं ददाति एकनिमिषं नरेश महोदय भवान् कृपया वदति वा चर् नाम किम् चर् च ट
ट क प श श स अस्तु श श स विहाय च ट त क प इति अस्ति ते वर्णाः कीदृशाः वर्गस्य प्रथम वर्णः वर्गस्य प्रथमवर्णाः च ट त क प अतः वर्ग प्रथमाः अत्र हार्ड सन्धि इति चिन्तयन्तु स हार्ड सन्धि अतः अत्र किं वयं पूर्वं दृष्टवन्तः सद् चित् इति चिन्तयन्तु अत्र चकारः अस्ति परनिमित्तं च इस् अ हार्श अथवा हार्ड कॉन्सोनेंट अतः अत्रापि हार्ड कॉन्सोनेंट भवति हार्ड कॉन्सोनेंट नाम वर्ग प्रथमाः एव आदेशाः दकारस्य स्थाने तकारः आदेशः भवति अतः सत् चित् इति भवति तदनन्तरं किमपि क्षम्यतां सद् चित् अस्तु एतद् अस्तु प्रथमम् अस्तु प्रथमं जश्चसन्धिः तदनन्तरं स्तुत्वसन्धिः अतः सज्ज चित् इति भवति क्षम्यतां सज्ज चित् इति भवति अस्तु तद् अग्रे वयं पश्यामः च जकारस्य स्थाने वर्ग प्रथमः अस्ति चकारः अतः सच् सच्चित् इति भवति इतोपि एकम् उदाहरणं किं भवति अस्माकं पुस्तके किमपि उदाहरणं तट्टिका तट्टिका किं तत् तट्टिका तट्टिका न परन्तु सः ष्टुत्वसन्धिः किल मृच्छकटिका मृच्छकटिका सट्टिक् मृच्छकटिका अस्तु अस्तु एकं अस्ति ष्टुत्व मृच्छकटिका crosses through so many sandhis आम् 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 अस्तु एकम् अहं अस्माकं पुस्तके एतदस्ति उद् कर्णः उद् कर्णः इति भवति अत्र पश्यन्तु क इति दिस् इस् अ हार्श कॉन्सोनेंट सो द दकारस्य स्थाने अपि हार्श कॉन्सोनेंट आगच्छति आदेशः भवति अतः अत्र उत् इति उत् कर्णः इति भवति एवम् उदाहरणमस्ति चर्त्वसन्धौ so if you look these are complementary sandhis jashtra sandhi is a soft sandhi chartha sandhi is the corresponding hard sandhi depending on the paranimittam if it is soft then the sthani also becomes soft paranimittam if it is hard then the sthani also becomes hard iti atra dakarasya sthane takarah agachati this is a straightforward way to remember these two sandhi anushtup chandah api anushtup chandah also anushtup plus chandah anushtup उत्तमम् उदाहरणम् अत्र पश्यन्तु छ is also hard harsh consonant अतः परन्तु बकारः soft अस्ति so the bakara also has to become hard तर्हि प्रथवर्ग प्रथमाः अत्र आदेशरूपेण आगच्छन्ति अनुष्टुप् इति प्लस् छन्दः अनुष्टुप् छन्दः इति एवं चर्चा सन्ति अस्तु उत्तमम् उदाहरणं धन्यवादः
महोदय एकः प्रश्नः महोदय I don't know if it is feasible. पृच्छामि वर्गस्य पूर्वनिमित्तं वर्गस्य तृतीयव्यञ्जनम् अपि परनिमित्तं वर्गस्य प्रथमम् अथवा द्वितीयव्यञ्जनम् आगच्छति चेत् which jashtva or chartva, which will take precedence? I don't know if there is a word like that, but I'm asking just अस्तु स्थानी अस्ति वर्ग तृतीयः वा अथवा चतुर्थः परनिमित्तम् अस्ति वर्ग प्रथमः द्वितीयः एवं वा आम् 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 so अस्तु I don't know if there is a I'm just curious. I don't know if it is possible at all. I'm just wondering. Because asmad patram, this is what he is trying to say. Asmad patram. Yeah, asmad patram. Asmad patram. It becomes asmat patram. Asmad patram. Astu. Atra Paranimittam eva drashtavyam. So the paranimittam is harsh. Therefore, stani also has to become harsh. Ataha asmat patram. Okay. So if stani is soft consonant, then it becomes the puranimittam. Okay. Paranimittam anusarati. Whatever is the paranimittam, it also changes to that. Okay. Thank you. धन्यवादः. अत्र अपि च पुनः अत्र अस्मद् फलं तत्र अस्मद् फलम् इति चिन्तयतु एतदपि अत्र पकारः अपि हार्ष् एव सो इट् बिकम्स् अस्मत् फलम् इति इतोपि एकम् उदाहरणं तदेव अस्तु So soft and hard sandhis we have seen. Now we will look at the chutva sandhi. महोदय स्वल्पं बृहत् कर्तुं शक्नोति वा? बृहति करोमि एकनिमिषम्. इदानीं दृश्यते वा? सम्यक्. क्षम्यताम्. धन्यवादः. अस्तु. अत्र So in Anushtup Chandaha, just because Cha is the second Varga Dvitiya, the Spa does not become Varga Dvitiya. So there's no correspondence, huh? No. If it has to become hard, it will become only the Char, Varga Pratamaha eva. Tadartameva atrapi aham darshitavan. Even though Pa is the first and Pa is the second, tathapi the way it becomes hard is only through the Varga Pratama. Asmat Patram, Asmat Phalam eva. Astu. Thank you. Anantaram asti Chutva Sandhihi. Atra Chutva Sandhau Pratyaharaha Nasti. Pratyaharaha Nasti Chu ityeva Adeshaha. Chu nama Chavargaha. Kuchu tu iti varga nirdeshartam evam uchyate. Atha chu nama cha ja na iti. Atra plus shakaraha. Yete sarve adesha rupena agacchati iti chutva sandehe niyamaha. Atra chutva सन्देहे उदाहरणं किं भवेत् अस्तु अत्र एकः अंशः अस्ति दृश्यते आम् एकनिमिषम् एकः अंशः अस्ति अत्र here it is easiest to remember the sutram अत्र स्तोः नाम स्तु इति चिन्तयन्तु. So whenever this stu is a
purvanimitam or paranimitam of stew, then the stew changes to stew. अत्र पश्यन्ति चेत् स्तु वर्णाः प्लस stew will become stew plus stew. अत्र पूर्वनिमित्तं भवति, क्षम्यताम्, अत्र परनिमित्तं, the stew is the paranimittam, the stew is the sthani. तथैव stew plus stew. Actually, there are two patterns encoded in this single sutra. Purvanimitam api asti, paranimitam api asti. Becomes stew, punah stew plus stew. Parantu atra dvitiyah eva sthani. Atra purvanimitam bhavati. The examples are mostly for this. There are very few examples for the second. Atra kim udaharanam asti? Tatshivah or something. No. Tat Shivaha va? Tat कश्चन कश्चन तदपि एकनिमिषम् अत्र तत् प्लस् च तत् प्लस् च तच्च किं भवति अत्र तत् शिवः प्लस् च तच्च तत् शिवः भवति. But it does not fall under this sutra. I think. परन्तु कथं भवति शैलजा महोदय, कथं भवति? प्रथमं तच्चिति भवति, स्तोः स्तुनश्चुः इति कारणेन. अनन्तरं छत्वमपि भवति, शकारस्य स्थाने छकारादेशः अपि भवति, अतः तच्छिवः इति भवति. आम् सत्यं, परन्तु प्रथमं तच् एव भवति वा? प्रथमं झष्त्वं भवति, अनन्तरं छत्वं भवति, अनन्तरं क्षुत्वं भवति. अस्तु, तर्हि तद् शिवः, अनन्तरं जष्ट्वक् सन्देः कारणात्, अनन्तरं तज् एव किल, तज् शिवः इति अत्र श्चुत्व कारणात्, श्चुत्व सन्देः कारणात्, अनन्तरं तच् शिवः इति चर्त्वसन्देः, अनन्तरं छत्वमपि भवति. अस्तु, तदनन्तरं अस्तु छत्वं वयं न पठितवन्तः, परन्तु अत्र टच् इति भवति. अस्तु, तद् वयम् अग्रे पठिष्यामः. परन्तु एवम् अत्र अस्माकं पुस्तके इतोपि एकम् उदाहरणम् आसीत्. निश्चयः, निस् प्लस् चयः निश्चयः. अस्तु, तदपि उत्तमम् उदाहरणमेव. यज्ञः, एकनिमिषं, यज्ञः अपि. एवं वा? नः तत् न. अस्तु, अत्र पश्यन्तु, सकारः अस्ति, अत्र चकारः एवम् अस्ति. अत्र एवं अत्र सकारः अस्ति,
च इति चु इत्यस्मिन् अन्तर्भवति, अतः निश्चयः इति भवति. So the stu gets replaced by chu, which means the tavarga gets replaced by chavarga and the sa gets replaced by sha. The atra sa gets replaced by sha. Nishchayah evam bhavati. Kaschana kaschana evam tata eva bhavati. Atra tu atra pashyanti chet jakarah agachati. Jakaraha is actually stu and nakaraha is stu, because nakara is tata dada na, it is part of the tavarga. Jakara is part of chavarga. So when the chavarga combines with the tavarga, pura nimittam va bhavatu paranimittam va bhavatu, the tavarga gets replaced by the corresponding chavarga. अतः अत्र किं भवति? यद् वा यज् न महोदय, यज् यज् अनन्तरं नकारः स्थाने ञकारः. नकारस्य स्थाने पञ्चमवर्ग एवम् एतत् संयुक्ताक्षर आगच्छति. तर्हि यज्ञ इति भवति. This is an example of the पूर्वनिमित्तम्. अत्र यज् इति अस्ति, नकारः अस्ति, स्तु इत्यस्मिन् तवर्ग न भवति, तस्मिन् स्थाने द करेस्पाण्डिङ्ग् नकारः आगच्छति, अतः यज्ञ इति भवति इति रूपं सिद्ध्यति. अस्तु, एतद् श्चुत्वसन्धिः. तथा एव ष्टुत्. प्रश्नः अस्ति वा? क्षम्यतां महोदय, तत् शिवः पुनरपि एकवारं कृपया can you please explain that how jashtva is okay, chutva and chutva, can you chutva, can you please explain me? So tad shivah, and then how did it become tad shivah? Atra takarah astu, atra whenever the tavarga and chavarga combine, so atra pashyati chete the tavarga combines with astu, stu combines with the chavarga or the shakara. Okay, shakara. Okay, thank you. Okay, got it. Thank you. Avagata. Thank you. Mahoday, this is not related to, I mean, directly related, but in the sutra, how do they say that it is vice versa is pointed out? I mean, if it's not, if it's out of scope, no need. But अस्माकं कृते औट् आफ् स्कोप् एव, परन्तु चिन्ता नास्ति. अत्र यथा अत्र चुना इति प्रत्येकं सत्यं प्रत्येकं विभक्तेः किम् अर्थः अस्ति. इदानीं पञ्चमविभक्तिः चेत् पूर्वनिमित्तं सूचयति, अपि च सप्तमी विभक्तिः अस्ति चेत् परनिमित्तं सूचयति, प्रथमा विभक्तिः स्थानीं सूचयति, एवं तृतीया विभक्तिः indicates योजनम्, it indicates both परनिमित्तम् and पूर्वनिमित्तम् इति अर्थः. अतः both of these templates form. Okay. Thank you. क्षम्यतां, प्रथमा विभक्ति indicates the आदेशः, अपि च षष्ठी विभक्तिः indicates the स्थानी. अस्तु, एवम् अस्तु. तथा एव ष्टुत्वसन्धिः इति वयं दृष्टवन्तः. तत्र करस्पाण्डिङ्ग् सन्धिः ष्टु इति shows how smart they were. Smart is a small word. सत्यं. एवम् अत्र आदेशरूपेण एतद् शकारः, मूर्धन्यशकारः अपि च टवर्गः. अत्र पुनः एवं सूत्रमस्ति, स्तोः, परन्तु अत्र ष्टुना ष्टुः इति भवति.
टुनाष्टुः इति भवति अत्र पुनः स्तु एव स्थानी always stu is the स्थानी प्लस ष्टु इति अत्र एतदेव so when the takara associates with tavarga, just like when it associates with chavarga athava shakara, it gets replaced. Tatha eva atra when it associates with the murdhanya shakara athava tavarga, then it changes into that same thing. Evam api cha atra पूर्वनिमित्तम् अपि स्यात् अत्र ष्टु इति पूर्वनिमित्तम् अपि स्यात् becomes atra evam the tavarga again changes to tavarga atra kim udaharanam asti उत्टङ्कनम् उत्टङ्कनम् उत्टङ्कनं वा एकनिमिषं पश्यामः उत्टङ्कनम् अत्र तवर्गः आगच्छति परनिमित्तम् अस्ति टवर्गः ष्टु इत्यस्मिन् अन्तर्भवति अतः एतस्य तकारस्य स्थाने टकारः आगच्छति आदेशः भवति उत्टङ्कनम् इति उत्टङ्कनम् इति अस्तु उत्तमम् एवं अस्तु एवं किम् उड्डयते उड्डयते प्रथमं जष्ट्वम् उद् प्लस डयते अनन्तरं ष्टुत्वम् अनन्तरं ष्टुत्वम् अस्तु एवं भवति अत्र एतदपि वयं दृष्टवन्तः क्रमः the order in which we have to apply the व्यञ्जन सन्धयः प्रथमं जष्ट्व सन्धिः करणीयः अनन्तरम् अस्ति ष्टुत्वम् अथवा ष्टुत्वम् जी स्क्रीन पार्शियल இருக்கு சென்டர்ல இல்ல ப்ளீஸ் इदानीं सम्यक् अस्ति वा No, I am not able to see the screen. You are being yeah, I will see. Yeah, इदानीं सम्यक् अस्ति अस्तु अस्तु उत्तमं प्रथमं जष्ट्वं तदनन्तरं ष्टुत्वम् अथवा ष्टुत्वम् अन्ते चर्त्वम् इति अन्ते चर्त्वम् इति एवं क्रमः एषः so these four often come together अतः एवं क्रमः भवति so the important example to remember पूर्वमेव अहम् उक्तवान् सत् चित् इति उदाहरणम् अत्र प्रथमं जष्ट्वसन्धेः निमित्तम् अस्तु अत्र पश्यन्ति चेत् अस्तु it becomes sad plus chit वस्तुतः अस्तु अन्ते जष्ट्वसन्धेः प्रभावः नास्ति in the end because this is a harsh consonant due to chartva sandhi it will again change back to the harsh consonant eva परन्तु यदा क्रमशः वयं प्रवर्तयामः चेत् एवं भवति सद् चित् अत्र जष्ट्वसन्धेः कारणात् अनन्तरम् अत्र दकारः अस्ति तवर्गे अन्तर्भवति चकारः अस्ति चवर्गे
अन्तर्भवति अतः श्चुत्वं प्रवर्तते श्चुत्वं प्रवर्तते अतः एवं सत् महोदय तत्र जस्त्वं किमर्थं भवति किमर्थं जस्त्वं महोदय तदेव अहम् उक्तवान् in the end jastvam actually does not take place it will again convert back to using chartvam but in the Paniniya grammar way this is how we manipulate पदान्ते अस्ति चेत् जष्ट्वं करणीयः एव निमित्तं किमपि नास्ति नावश्यकम् आमां सत्यम् अस्तु अत्र in fact this when we say sat plus chit this is harsh, right? That is hard. This is harsh. This is also harsh. Aham angikaromi. Parantu there is a way to manipulate this to get to the final form. So according to the Paniniya Vyakaranam, Jastvam actually does not have a paranimittam. Kim jalam jashonte ityeva sutram asti. It ante asti chet we have to always convert it iti sutram. So when we manipulate it, it becomes this way. But again, it will change back to a harsh consonant at the end because of chartvam. The reason we need to go through this process is so that there is a chance for the chutva sandhi to take place. Sajj plus chit iti chutva sandehe karanata agachati. But we were saying that only if it's a hard consonant, we have to change it to a hard consonant, right? For just for. But this is an exception then? No. Why are we changing it to da? It's just the priority he's saying, I think. Just first, this Jastvam has to happen as per the sutras. Yeah, but Jastvam is when you replace it with a hard consonant, right? Here we are not replacing it with a hard consonant. Satyam. So when Jastvam alone applies, without interaction with the other sandayaha, tarhi, it will only happen when we have a soft consonant here. When we have a hard consonant, one step Jastvam will not apply. Parantu atra bahavaha sandayaha pravartante. Many sandhis apply. In that case, we have to go through this manipulation. Aham avagachami kinchit ishtakaram asti. Parantu etad pashyantu bhavantaha avagamisyanti. Atra sad chit iti bhavati. Tadanantaram दकारस्य स्थाने अत्र चकारः अस्ति तवर्गः अस्ति चवर्गः अस्ति अतः श्चुत्वं प्रवर्तते in the श्चुत्वं the tavarga is replaced by the corresponding chavarga sajj chit श्चुत्वं तदनन्तरं chartvam bhavati atra this is a harsh consonant, this is a soft consonant, so this also has to become a harsh consonant, hard consonant. Sach plus chit iti bhavati. Evam chartva sandehe karanate evam bhavati rupam siddhyati sachit iti. Evam vayam atra astu pratamam jastvam na kurmah chet, if we don't do jastvam, then no manipulation is astu vaktam shaknuvanti that directly we can apply chartvam astu chutvam here. If we apply chutvam here, we'll get such chit iti tatapi kartum shaknumah. The point is to somehow get the answer at the end. There are many vyakarana niyamaha astu vyakarana paddhatayah idanim तत्र सरस्वती कंठाभरणम् इति एकं भोजराज विरचितम् एकं व्याकरणम् अस्ति तत्र the manipulations are a bit different from Paniniya Vyakaranam.
अतः एवं तत्र maybe they have a different way of deriving sachit. All this is just grammatical manipulation. परन्तु अन्ते तु एवं रूपं सिद्ध्यति. तदेव मुख्यः अंशः. अस्तु, एतद् वयं दृष्टवन्तः. So these four are a set of sandhis that go together because they interact in this order. Pratamam jastam, anantaram stutvam shtutvam, ante chartvam bhavati iti. अस्तु, एतावत् पर्यन्तं वयं पूर्वमेव पठितवन्तः. इदानीं किं कुर्मः? किञ्चित् अभ्यासं कुर्मः. अहम् एकं करोमि. मम स्क्रीन् दृश्यते वा इति भवन्तः कृपया वदन्तु. इदानीं दृश्यते वा? किं दृश्यते अत्र? सन्धि एक्सर्सैस्. अस्तु, उत्तमम्. इदानीं वयं कुर्मः. प्रथमं किञ्चित् अभ्यासार्थं वयं कुर्मः. अस्तु, पाठाः जस्त्वसन्धिः. अस्तु, so actually even here it is given. अत्र एवं पश्यन्तु अहं कथम् एतद् करोमि. एवं करोमि. क्षम्यताम्, एकनिमिषम्. अत्र पश्यन्तु. When the first four letters of a varga at the end of a word are followed by vowel or mridu vyanjana, they are replaced by the third letter of the corresponding varga. Iti atra aham uktavaन् mridu vyanjanam paranimittam asti chet अथवा स्वरः अथवा मृदु व्यञ्जनं परनिमित्तम् अस्ति चेत् स्थानी अपि किं मृदु व्यञ्जनं भवति. आदेशरूपेण मृदु व्यञ्जनम् आगच्छति. The third letter is the मृदु व्यञ्जनम्. अत्र वाक् ईशः, अच् अन्तः. अत्र स्वरः अस्ति अच्, जकारः अस्ति अजन्तः इति. अतः वर्गीयव्यञ्जनम् अत्र स्थानी अस्ति वर्गीयव्यञ्जनं प्लस् स्वरः अथवा मृदुव्यञ्जनं तद्वर्गीय तृतीयव्यञ्जनं प्लस् स्वरः अथवा मृदुव्यञ्जनम् इति भवति. अत्र वर्गीयव्यञ्जनं प्लस् मृदुव्यञ्जनं तद्वर्गीयव्यञ्जनं प्लस् मृदुव्यञ्जनम् इति भवति. So the soft becomes soft. Any hard becomes soft. अत्र वाक् प्लस् व्यवहारः अत्र वकारः अपि मृदुव्यञ्जनमेव अस्ति. वयं दृष्टवन्तः अश् इति प्रत्याहारेण गृह्यते. एवं वाग् व्यवहारः अच् अज्वर्णः इति भवति. एवम् अत्र इतोपि उदाहरणानि दत्तानि सन्ति. प्रत्यक् आत्मा प्रत्यग् आत्मा इति भवति. परन्तु अत्र the same confusion that we came across, atra the Paninian rule for Jashta Sandhi does not specify a particular para nimittam. It just says that the third letter of the varga will be the adesha. However, there is another sandhi, Chartva Sandhi, which would occur when the third letter is followed by Karkasha Vyanjana. We have seen Chartva Sandhi nama hard sandhi. And Chartva Sandhi would convert that letter to the first letter of the varga. Astu. Atra etad dattam asti. Therefore, by elimination, we have stated that Jashta Sandhi occurs when followed by Swara or Mridu Vyanjana. Because of this, Jashta Sandhi can also occur when there is no letter following, that is at the end of the sentence. Astu. Atra, the same confusion that we had. Why apply Jashta Sandhi if the following letter is harsh? Kadachite tat karaniyah eva. Sah sandhi karaniyah eva. Astu. Atra एवम् अभ्यासः एकम् अभ्यासं कुर्मः झटिति अवगमनं भविष्यति. किञ्चित् वयं कुर्मः. इदानीं शारदा महोदय भवती आरम्भं करोतु कृपया. अत्र तदपि
फोर्थ चतुर्थं तदपि उत्तमं धन्यवादः इदानीं परमेश्वरन् महोदय भवान् कृपया करोतु सद्गुणः सेकेंड वन अस्तु धन्यवादः प्रिया महोदय भवती करोतु महोदय अप् जलम् अत्र अप् जलम् इति भवति अब्जलं कः पर्यायः तृतीय पर्याय उत्तमं धन्यवादः अनुराधा महोदय भवती करोतु अस्तु सो दिस् इस् वन् एक्सेप्शनल् केस् अहं पूर्वमेव उक्तवान् षकारस्य स्थाने डकारः आगच्छति एतत् जानन्तु इन् द जस्टिस् षष्ठान आननः षडाननः चतुर्थी फोर्थ वन अस्तु उत्तमं धन्यवादः which software महोदय what software is this सन्धिः आम् आम् व्योम संस्थायाः सन्धिः इति अस्ति I will show you after we finish the exercise. Thank you. Surya Mahodaya, Bhavati कृपया करोतु. शैलजा महोदय भवती एतत् करोति वा? जगत् गुरुः जगद्गुरुः द्वितीयः. उत्तमम्. अस्तु वेङ्कटरामन् महोदय. देवता प्रथमं वाक् देवता. उत्तमम्. अस्तु भाग्या महोदय. तत् यथा तद्यथा द्वितीयम्. तद्यथा उत्तमम्. நாளைக்கு உருளைக்கிழங்கு வச்சுப்போம். இன்னைக்கு தடியங்காய் கூட்டு பண்ணி இன்னைக்கு தடியங்காய் கூட்டு சாம்பார் பண்ணி अस्तु இங்க கொஞ்சம் அனுப்புனீங்கன்னா நல்லா இருக்கும். दादा महोदयस्य गृहे किं करोति इति अस्तु सजीव महोदय भवान् कृपया करोतु. षट् दर्शनानि प्रथमम्. अस्तु अन्तिमम् अस्ति. अनुराधा महोदय भवती एव एतत् करोतु. स्वर्गात् अपि स्वर्गादपि स्वर्गात् अपि प्रथमं फर्स्ट वन. प्रथमम् एवं. यस. अस्तु उत्तमम्. महोदय this software is very good. It's very useful. I think this software very good. जस्त्व सन्धिः इदानीं ज्ञायते. So in the जस्त्व सन्धि it is a soft सन्धि इति मनसि चिन्तयन्तु. अनन्तरं वयं चर्त्व सन्धिं कुर्मः. चर्त्व सन्धिं कुर्मः. अत्र पश्यन्तु when the कर्कश व्यञ्जनं परनिमित्तम् अस्ति harsh कठोर व्यञ्जनं खर् इति प्रत्याहारे ये वर्णाः गृह्यन्ते ते परनिमित्तेन आगच्छन्ति चेत् the preceding varna should also be harsh and the harsh will be represented by the varga pratamaha char iti chattata kapa iti char varnaha atra dig palaha atra gakarah मृदु व्यञ्जनम् अस्ति परन्तु पकारः तु कर्कश व्यञ्जनम् अस्ति. अतः गकारस्य स्थाने तत् वर्ग प्रथम व्यञ्जनम् आदेशरूपेण आगच्छति. दिक् पालः एवं. विराट् पुरुषः इति एवम्. अस्तु अत्र इतोपि
विपत् कालः अनुष्टुप् छन्दः वयम् एतत् सर्वं दृष्टवन्तः अस्तु अभ्यासः वेङ्कटरामन् महोदय कृपया आरम्भं करोतु अस्मद् पुत्रः अस्मद् पुत्रः अस्मत् पुत्रः प्रथमम् उत्तमम् अत्र पकारः कठोरव्यञ्जनं कर्कषव्यञ्जनम् अस्ति अतः अत्र दकार इस् साफ्ट् सो इट् आल्सो हेस् टु बिकम् हार्ड् कथम् आगच्छति वर्गप्रथमः आदेशः आम् अतः अस्मत् पुत्रः इति उत्तमं धन्यवादः भाग्या महोदय ताराषाढ सर्वः ताराषाढ सर्वः अत्र तुराषाढ इति तुराषाढ सर्वः तुराषाढ टकार भवति वा तुराषाढ सर्वः प्रथमम् अत्र तुराषाढ इति किम् इति कोऽपि जानाति वा अस्तु इन्द्रस्य एक नाम अस्ति तुराषाण् इति अस्तु तुराषाढ इति अस्तु सचिव महोदय भवान् एतत् करोति वा महोदय sorry what was I asking? No, that sa should become sha, na? Sha, sakarah. एकनिमिषम् तत् श्रुत्वा सन्देहे भवति अत्र न भवति अत्र टकार टु इति अस्ति सर्वः टु अस्ति अत्र Shtutva only will take place here. Does sa come under char or no? Yeah, it is two varga. भवती वदति अत्र ष्टु इति ष्टुत्वं भवति इति वदति वा आम् अनन्तरं चर्त्वं पुनः भवति किल अतः अन्तिमफलितरूपं तु तुराषाढ सर्वः एव भवति अस्तु तर्हि ष्टुत्वम् आगच्छति चेत् तर्हि डकारस्य स्थाने किं भवति सर्वः भवति ष्ठुना ष्टुः इति अस्ति किन्तु ठोरणाम् इति अस्ति न पदान्तात् ठोरणाम् इति अस्ति किल अतः अस्तु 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 व्याकरणे नियमाः सन्ति यथा शैलजा महोदया उक्तवती एकनिमिषं दर्शयामि This is an exception. So there is an exception for shtutva sandhi. This exception literally has the same example. Shad santaha will remain shat santaha. Atra shtuna shtuhu will not apply.
Padantat tavarga does not cause the shtutvam of sakara or a tavarga letter that follows it. एवं अपवादः अस्ति. उत्तमः प्रश्नः. अहमपि विस्मृतवान्. एवम् अत्र तस्मादेव कारणात् चर्त्वमेव अत्र प्रवर्तते. चर्त्वं वयं जानीमः तुराशाट् इति रूपम्. अस्तु. उत्तमः प्रश्नः. भवती एव अग्रिमं करोतु. अत्र उत्पतति उत्पतति सेकेंड वन पतति. उत्तमः. प्रिया महोदय. न श्रूयते किमपि प्रायः. भवती म्यूट् मध्ये अस्ति. अस्तु, प्रायः व्यस्ता अस्ति. चिन्ता मास्तु. शैलजा महोदय, भवती करोति वा एतत्? तादृग् कर्म तादृक् कर्म चतुर्थाक्रम. अस्तु, उत्तमं. सूर्या महोदय अग्रिमम्. सम्पत् कारणं ककारः कर्कषव्यञ्जनः द्वितीयपदस्य प्रथमवर्णः अन्तिमवर्णः अपि दकारस्थाने तकारः भवति. सम्पत् कारणं तृतीयम्. उत्तमम्. उत्तमं, धन्यवादः. नरेश महोदय. परिव्राट् संगः प्रथम परिव्राट् संगः. पुनः ष्टुत्व सन्देहे अपवादः. अस्तु, परिव्राट् संगः. अस्तु, परमेश्वर महोदय. सम्पत्कुमारः तृतीयम्. उत्तमम्. हेमा महोदय. विपद् प्रतीकारः विपत् प्रतीकारः चतुर्थम्. अस्तु, शारदा महोदय. ऋग्वेक् कुत्र तृतीय ऋग्वेक् कुत्र द्वितीय ऋत्विक् कुत्र इति. राम महोदय, भवान् समापयति वा? षड् खाद्यानि षट् खाद्यानि इति द्वितीयः पर्यायः वयं चिनुमः. उत्तमम्. अस्तु, अत्र अस्तु, वयम् अग्रिमे वर्गे कुर्मः. अहं किमपि अन्यत् कर्तुम् इष्टवान् अस्मिन् वर्गे, परन्तु चिन्ता नास्ति. अग्रिमे वर्गे वयं शुत्वं ष्टुत्वम् इति समाप्य अग्रे गच्छामः. इतोपि कुर्मः. महोदय, परीक्षायां व्याकरणप्रश्नानां कृते कति अङ्कानि भवति? कति अङ्कानि इति अहं झटिति वक्तुं न शक्नोमि, परन्तु परीक्षायां प्रायः अन्तिमरूपं जानीमश्चेत् पर्याप्तं. कथम् एतद् सिद्ध्यति इति सर्वं तत्र लेखितुम् अपेक्षा नास्ति. अतः अस्तु, अहं we will do some sample papers. तदा दृश्यते, परन्तु अहं अस्तु
जष्ट्वसन्धिः सन्धेः कारणात् एवं भवति इति सर्वं तथा प्रश्नः न भवति इत्येव चिन्तयामि. इट् विल् जस्ट् आस्क् यू द फैनल् फार्म्, रूपम्, अन्तिमं रूपं किम् इति. परीक्षा कदा अस्ति महोदय? अस्माकं परीक्षा तु प्रायः अग्रिमे वर्षे, अग्रिमस्य वर्षस्य आरम्भे भवति. जान्वरी अथवा फेब्रवरी मासे भवति. प्रायः जान्वरी मासे भवति. अहं चिन्तयामि नवम्बर् मासे अस्ति. नवम्बर् मासे प्रायः अत्र US अमेरिकादेशे तस्मिन् समये भवति, परन्तु वयं कोयम्बत्तूर् प्रान्ततः एव परीक्षां स्वीकुर्मः. तत्र जान्वरी अथवा फेब्रवरी मासे एव प्रचलति इति चिन्तयामि, परन्तु निश्चयं करोमि. महोदय, गतवर्गस्य मुद्रणम् आरोपितं वा? न आरोपितम्. न आरोपितम्. अस्तु, विस्मृतवान्. अहं करिष्यामि. एतस्य कक्षा अनन्तरं करिष्यामि निश्चयम्. अद्य मुद्रणमपि कृपया. आमाम्, अद्यतनमुद्रणमपि करोमि. अत्र पश्यन्तु, भवन्तः जानन्ति अत्र व्योमसंस्कृतपाठशाला अस्ति. तत्र तेषाम् इतोपि एकं जालस्थानम् अस्ति, digitalsanskritguru.com इति. तत्र गच्छन्ति चेत् they have many products. अत्र पश्यन्तु, धातूनां रूपाणि, अपि च अष्टाध्यायी पारायणम्, एवं अत्र सन्धिः इति एकमस्ति, समासः इत्यपि अस्ति. बहु उपयोगाय एव सर्वाणि उपकरणानि. अतः यदि भवन्तः इच्छन्ति तत्र गत्वा भवन्तः क्रेतुं शक्नुवन्ति. एतदेव अहमपि कृतवान्. एवं भवन्तः क्रेतुं शक्नुवन्ति. अस्तु, परन्तु विण्डोस् OS इत्यस्मिन् एव चलति. अस्तु, इतोपि there are many more interesting tools here. कृपया तत्र गत्वा पश्यन्तु. अस्तु. They are e-books or actual hard copies? E-books? अत्र e-book इति भवति. ओके. कथासङ्ग्रहः, बहु वस्तूनि अत्र सन्ति. बहूनि वस्तूनि अत्र सन्ति. कृपया गत्वा पश्यन्तु. they have शिशूनां कृते अपि बहूनि सन्ति. अस्तु, एतेन वयम् अद्यतनकक्षां समापयामः. क्षम्यताम्, अहं किञ्चित् इतोपि कर्तुम् इष्टवान्, परन्तु चिन्ता मास्तु. एतद् सम्यक् भवति, एषः अभ्यासः. अग्रिमे वर्गे वयम् अनुवर्तयामः. अस्तु, एतेन वयं समापयामः. प्रश्नाः सन्ति चेत् कृपया अग्रे मङ्गलश्लोकात् अनन्तरं पृच्छन्तु. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओम्. श्रीगुरुभ्यो नमः. हरिः ओम्. अस्तु, सर्वेषां धन्यवादः महोदय. धन्यवादः. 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 धन्यवादः.